अभिवादे अहमस्मि नीतीश भारद्वाजः अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे सर्वादौ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य झारखण्ड राज्याय प्रदद्यात् 6 वन्दे भारत इति रेलयानानाम् उपायनं। टाटानगरे प्रधानमन्त्री नैकासां विकासपरियोजनानां कुर्यात् शिलान्यासं सहैव राष्ट्राय समर्पयेत् नैक विकासकार्याणि। प्रधानमंत्री मोदी जमशेदपुरे प्रधानमंत्री आवास योजना अंतर्गतं 2 कोटि गृहाणाम् आवंटनस्य कुर्यात् शुभारम्भम्। 20,000 लाभार्थिभ्यः अनुमोदनपत्राणि अपि वितरेत्। सहैव जनसभां च तत्र सम्बोधयेत्। पश्चिमबंगालस्य गांगेय क्षेत्रे ओडिशा झारखंड राज्ययोः च तीव्रवृष्टेः जलौघसङ्कटस्य च सम्भावना। धीवराः समुद्रतटं न गच्छेयुः इति प्रशासनपक्षतः परामर्शः। अग्रिमद्विदिवसं यावत् छत्तीसगढ़ बिहार पूर्वी मध्यप्रदेशेषु अपि अतिवृष्टेः अनुमानम्। देशस्य लोकसेवाप्रसारकस्य दूरदर्शनस्य अद्य 65तमः पूर्त्यवसरः। 1950-तमवर्षस्य सेप्टेम्बर् मासस्य 15 दिनाङ्के आरब्धमासीत्। दूरदर्शनेन भारतीयचलच्चित्रजगतः आरम्भः अभवत्। पञ्चचत्वारिंशीय चेस् ओलम्पियाड् इति प्रतियोगितायां भारतस्य अनुक्रमं जयः। चतुर्थचरणे सर्बियादलं पराजित्य भारतीयपुरुषदलं शीर्षस्थाने। तत्रैव भारतस्य महिलादलेन फ्रांस् दलं पराजितम्। वार्ताः विस्तृतीकृताः। प्रधानमंत्री नरेन्द्र मोदी अद्य झारखंड राज्याय 6 वन्दे भारत इति रेलयानानाम् उपायनं प्रदद्यात्। टाटानगरे प्रधानमंत्री नैकासां विकासपरियोजनानां शिलान्यासं कुर्यात्। तावत् प्रधानमंत्री मोदी जमशेदपुरे प्रधानमंत्री आवास योजनान्तर्गतं 2 कोटि गृहाणाम् आवंटनस्य अपि शुभारम्भं कुर्यात्। 20,000 लाभार्थिभ्यः अनुमोदनपत्राणि अपि वितरेत्। सहैव प्रधानमंत्री नरेन्द्र मोदी तत्र जनसभां च सम्बोधयेत्। प्रधानमंत्री जम्मू कश्मीरे निर्वाचनप्रचारम्भं कृतवान्। प्रधानमंत्री डोडा इत्यत्र स्वीय प्रथमजनसभां कृतवान्। प्रधानमन्त्रिणा उक्तं यत् स्वातन्त्र्यानन्तरं वैदेशिकशक्तयः सर्वदा राज्यनिर्वाचनेषु प्रभावयन्ति। तत्रैव सः उक्तवान् यत् परिवारवादस्य राजनीतिः जम्मूकश्मीराय बाधकत्वेन आसीत्। विपक्षमालोचयन् प्रधानमंत्री उक्तवान् यत् संविधानविषये ये वार्तां कुर्वन्ति ते एव जम्मूकश्मीरे बाबा साहेबस्य संविधानं न अनुमन्यन्ते। प्रधानमन्त्रिणा उक्तं यत् एतेषां दलानां नीतीनां कारणात् जम्मूकश्मीरस्य वञ्चिताः दशकैः अधिकारं प्राप्तुं न शक्तवन्तः इति। ये 3 खानदान मिलकर पहाड़ी समाज का आरक्षण फिर छीन लेंगे। जम्मू कश्मीर में अनेक लोगों को वोटिंग का जो हक मिला है वो भी छीन लिया जाएगा। 35A वापस आई तो माताओं बहनों के हकों पर फिर वही पुरानी पाबंदी लग जाएगी। आप याद रखिए, इनके घोषणा पत्र लागू हुए तो फिर स्कूल जलने लग जाएंगे, फिर बच्चों के हाथ में पत्थर होंगे, फिर हड़तालें होगी, कारोबार पर ताले लगेंगे, नौजवान बेरोजगार घूमेंगे। क्या आप इनको वो खौफनाक दिन वापस लाने देंगे क्या? वापस लाने देंगे क्या? प्रधानमंत्री नरेन्द्र मोदी प्रधानमंत्री आवासे एकस्य गोवत्सस्य जन्मनः विषये प्रसन्नतां प्रकटयन् एकं चलच्चित्रं स्थापितवान्। सः लिखितवान् यत् अस्माकं शास्त्रेषु उक्तमस्ति यत् गावः सर्वसुखप्रदाः इति। लोककल्याणमार्गे प्रधानमंत्री आवास परिवारे नूतनसदस्यस्य शुभागमनम् अभवत्। प्रधानमंत्री आवासे प्रियमातृगोः नववत्सं जन्म दत्तवती, यस्य ललाटे ज्योतिचिह्नमस्ति, अतः मया तस्य नाम दीपज्योति इति निश्चितम्।
देशस्य लोकसेवा प्रसारकस्य दूरदर्शनस्य अद्य 65तमः पूर्त्यवसरः अस्ति। ध्यातव्यमस्ति यत् नवपञ्चाशदुत्तरनवदशशततमवर्षस्य सेप्टेम्बर् मासस्य 15 दिनाङ्के एव दूरदर्शनस्य प्रसारणम् आरब्धमासीत्। एतेन सहैव दूरदर्शनेन स्वस्मिन् राष्ट्रस्वरत्वं समाविश्य देशस्य एकतां संस्कृतिं च सुदृढवत् अथ शिक्षास्थितिं च सम्प्रासारयत्। सूचना प्रसारण मंत्रालयेन महत्वपूर्ण वर्षपूर्त्यवसरे डीडी नेशनल इत्यत्र दिल से दूरदर्शन DD@65 इत्याख्यः कार्यक्रमः प्रसारितः स्यात्। कार्यक्रमः एषः अद्य प्रातः 10 वादने प्रसारितः स्यात्। हरियाणा राज्ये आगामी विधानसभा निर्वाचने प्रचारार्थम् आम आदमी पार्टीति दलेन स्वीय 40 मुख्यप्रचारकाणां सूचिः प्रकाशिता। सूचौ दिल्ल्याः मुख्यमन्त्रिणः अरविन्द केजरीवालस्य नाम समाविष्टमस्ति। केजरीवालस्य पत्न्याः सुनीता केजरीवालस्य नाम अपि एतस्यां मुख्यप्रचारकाणां सूचौ प्रमुखतया समाविष्टमस्ति। अवधेयमिदं यत् सितम्बर मासस्य 13 दिनाङ्के दिल्ली मद्यनीति भ्रष्टाचार प्रकरणे दिल्ल्याः मुख्यमन्त्री अरविन्द केजरीवालः सर्वोच्चन्यायालयेन मुक्तिः प्रदत्ता आसीत्। केंद्रीय गृह सहकारिता मंत्री अमित शाह नवदिल्ल्यां हिंदी दिवसावसरे राजभाषा हीरक जयन्त्युत्सवस्य अखिल भारतीय राजभाषा सम्मेलनस्य च उद्घाटनसत्रं सम्बोधितवान्। कार्यक्रमस्य आयोजनं नवदिल्लीस्थिते भारतमण्डपम् इत्यत्र अभवत्। एतस्मिन् अवसरे सः उक्तवान् यत् हिंदी भाषा सम्पर्कभाषा अन्ताराष्ट्रियभाषा च करणीया। राजभाषायाः प्रचारः प्रसारः स्थानीयभाषासु सुदृढीकरणे आश्रयति। हिंदी को संपर्क भाषा, जन भाषा, तकनीक की भाषा और अब अंतर्राष्ट्रीय भाषा बनाने के संकल्प का दिन है। मैं आज इस मंच से देश और दुनिया में रहने वाले सभी हिंदी भाषी भाइयों बहनों और अन्य भाषा बोलने वाले मेरे जैसे हिंदी प्रेमियों को भी बहुत बहुत शुभकामनाएं और बधाई दें। उत्तर प्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः गोरखपुरे हिंदी दिवसावसरे आयोजिते एकस्मिन् कार्यक्रमे ज्ञानवापी विश्वनाथ धाम इति अस्ति इति उक्तवान्। मुख्यमंत्री उक्तवान् यत् ज्ञानवापी एव विश्वनाथ धाम अस्ति। एतं मस्जिद् कथनं दुर्भाग्यपूर्णमस्ति। तेन एतत् कथनम् आदिशङ्कराचार्यस्य वाराणस्यां भगवता सदाशिवद्वारा परीक्षायाः पुरातनकथायाः वर्णनावधौ उक्तम्। ज्ञान व्यापी की साधना के लिए दुर्भाग्य से वो ज्ञान व्यापी आज लोग उसको दूसरे शब्दों में मस्जिद कहते हैं, लेकिन वो ज्ञान व्यापी साक्षात विश्वनाथ ही है। जिस ज्ञान व्यापी की उपासना के लिए आप केरल से चल करके यहां आए हैं, मैं उसका साक्षात स्वरूप विश्वनाथ हूं, तो वह उनके सामने नतमस्तक होते हैं और उन्हें इस बात का पश्चाताप होता है कि नहीं, ये जो भौतिक अस्पृश्यता है यह न केवल साधना के मार्ग का सबसे बड़ी बाधा है, बल्कि राष्ट्रीय एकता और अखंडता की भी सबसे बड़ी बाधा है। और इस बड़ी बाधा को अगर हमारे समाज ने समझा होता तो देश कभी गुलाम नहीं होता। पश्चिम बंगाल राज्यस्य कोलकाता नगर संबद्धे दुष्कर्म हत्यादि प्रकरणे चिकित्सकानां विरोधः निरन्तरं जायमानः अस्ति। ह्यः प्रचण्डवृष्ट्यामपि चिकित्सकाः विरोधस्थले एव दृष्टाः। मुख्यमंत्री पदासीना ममता बनर्जी इत्यसौ स्वास्थ्यभवनस्य बहिः निरन्तरं विरोधं कुर्वन्तः ये चिकित्सकाः तान् कार्यावरोधं समापयितुं मुख्यमन्त्रीरूपेण न प्रत्युत भगिनीत्वं सम्पाद्य मेलनोन्मुखा दृष्टिं गता। तया अन्वेषणं सम्यक् भवेत् नाम इत्यपि उक्तम्। चिकित्सकानां विरुद्धं न किमपि कार्यजातम् अनुष्ठीयेत इत्यपि तत्पक्षतः आश्वासनं ख्यापितम्। परन्तु चिकित्सकाः तु सन्ततं ममता बनर्जी इत्येतस्याः विरुद्धं घोषवचनं सम्प्रयुज्य कार्याविरोध विषये अवदन्
यत् अग्रिमेषु समुपवेशनेषु ते निर्णयं करिष्यन्ति यत् अग्रे रणनीतिः का भविष्यति। पश्चिमबङ्गालराज्यस्य दुष्कर्म हत्याप्रकरणे चिकित्सकानां राज्यप्रशासनस्य च मध्ये जायमानस्य विरोधस्य समाप्त्यर्थम् अनेक समुपवेशनानि जातानि। तावदधुना चिकित्सकाः राष्ट्रपतिं प्रधानमन्त्रिणं च अस्मिन् विषये हस्तक्षेपं विधातुं प्रार्थितवन्तः। पश्चिमबङ्गालराज्यस्य कोलकातानगरसम्बद्धे दुष्कर्म हत्यादि प्रकरणे चिकित्सकानां विरोधक्रमे आर्जीकर महाविद्यालयस्य पूर्वप्राचार्यः सन्दीप घोषं तालासमारक्षी स्थानकस्य प्रभारिणम् अभिजीत मण्डलं केन्द्रीयान्वीक्षणाभिकरणं निगृहीतवत्। शिमलानगरस्य संजौली क्षेत्रे आरब्धः अवैध मस्जिद निर्माणपरः विवादः अधुना हिमाचलप्रदेशस्य अन्येषु जनपदेषु अपि स्वीयं प्रभावं दर्शयति। शिमला समीपस्थे संजौली क्षेत्रे तावत् विरोधस्य समये जातानां यष्टिकाप्रहाराणां विरोधाय शनिवासरे विश्व हिंदू परिषद अन्याः च हिन्दुसंस्थाः हिमाचलप्रदेशबन्धनस्य आह्वानं विहितवत्यः। एतस्य आह्वानस्य समर्थने राज्यस्य अन्येषु अनेकेषु जनपदेषु ह्यः मध्याह्नं यावत् बन्दः आचरितं गतः। शिमलानगरस्य समीपे सुन्नी बहुलक्षेत्रे ह्यः हिन्दुसङ्घटनानि विरोधप्रदर्शनं कृतवन्तः। एतस्मिन् विरोधप्रदर्शने महिलाः अपि भागं गृहीतवत्यः। संजौली क्षेत्रस्थिते मस्जिद इत्यत्र अवैध निर्माणं ध्वस्तुम् अथ समग्रान्वेषणं च कारयितुं जनाः आग्रहं कुर्वन्ति। तावद् एतेन सह कुल्लूनगरे अपि विरोधप्रदर्शनानि जातानि। देशस्य अनेकभागेषु वृष्टेः क्रमः जायमानः अस्ति। पश्चिमबङ्गालस्य गाङ्गेयक्षेत्रे ओडिशा झारखण्डराज्ययोः च तीव्रवृष्टेः जलौघसङ्कटस्य च सम्भावना ऋतुविज्ञानविभागेन प्रकाशिता अस्ति। अथ धीवराः समुद्रतटं न गच्छेयुः इति प्रशासनपक्षतः परामर्शः अपि ख्यापितं गतः अस्ति। अग्रिमद्विदिवसं यावत् छत्तीसगढ़, बिहार, पूर्ववर्ती मध्यप्रदेशेषु अपि अतिवृष्टेः अनुमानं प्रकटितमस्ति। पञ्चचत्वारिंशीय चेस् ओलम्पियाड् इति प्रतियोगितायां भारतस्य अनुक्रमं जयः। चतुर्थचरणे सर्बियादलं पराजित्य भारतीयपुरुषदलं शीर्षस्थाने शोभितमस्ति। तत्रैव भारतस्य महिलादलेन फ्रांस्-दलं पराजितम्। ओणम् इत्याख्य पर्वविशेषः अद्य आचर्यमाणः अस्ति। परिपक्वशस्यकालेन अथ पौराणिकमहाराजेन बलिना सम्बद्धं पर्व एतत् विशेषतः केरलराज्यं समेत्य सकले देशे उत्साहस्य वातावरणमस्ति। सांस्कृतिकपरम्पराणां पारिवारिकसमारोहाणां च अनुष्ठानम् एतस्मिन् दिने जायते इति अवधेयम्। प्रिय दर्शकाः, अत्र भवन्तः भवत्यः च विशेषतः सम्प्रार्थ्यते यत् अद्य प्रातः 7:30 वार्तावल्याः नवाङ्कस्य पुनः प्रसारणं भवन्तः निश्चयेन पश्यन्तु। वार्तासंस्करणमेतत् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।